हिमालय के विस्तार तक होती है मन की बात। अभिवादये, अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखाः वार्ताः। म्यांमार देशे पुनः अनुभूतङ्गतः भूकम्पः। भारतेन सहायतायै उत्थापितं पदक्रमम्। हिण्डन् विमानपत्तनस्थलतः प्रायः 15 टन् मिता सहायता सामग्री म्यांमार देशं प्रति प्रेषितं गता। प्रधानमन्त्री नरेन्द्र मोदी आश्वासितवान् भारत पक्षतः सर्वसम्भव सहायताम्। गृहमन्त्री अमित शाहः अद्य बिहार राज्यं गच्छति। राज्यस्य भाजपा नेतृभिः समं कुर्यात् समुपवेशनम्। आगामिनः विधानसभा निर्वाचनस्य रणनीतिविषये भवेत् चर्चा। अद्य प्रभृति दिल्ल्यां समारभते पर्यावरणविषये द्विदिवसीयं राष्ट्रिय सम्मेलनं। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः कुर्यात् उद्घाटनम्। पर्यावरणसम्बद्धेषु समाह्वानेषु अथ प्रबन्धने भवेत् गहन चर्चा। ट्रम्प इत्येषः उक्तवान् भारत संयुक्तराज्य अमेरिका मध्ये वाणिज्य कर विषये जायमाना चर्चा। समागमिष्यन्ति सुष्ठु परिणामाः। संयुक्तराज्य अमेरिकीयः राष्ट्रपतिः प्रधानमन्त्रिणं मोदिनं सुष्ठु मित्रत्वेन प्रतिपादितवान्। अन्ते तावत् ऋतौ परिवर्तनं समङ्कितं गतम्। पश्चिमबङ्गाल सिक्किम राज्यानि समेत्य देशस्य अनेकभागेषु वृष्टेः तीव्रवायोः च अनुमानम्। राजस्थाने तीव्रवायोः सञ्चेतनात् तावत् तापमाने समङ्कितं गता अपचितिः। इदानीं वार्ताः विस्तरेण। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः अद्य नवदिल्ल्यां पर्यावरणविषये ऐषमः राष्ट्रियसम्मेलनम् उद्घाटयेत्। एतस्य सम्मेलनस्य आयोजनं NGTT राष्ट्रियहरिताधिकरणद्वारा समाचर्यमाणम् अस्ति। द्विदिनात्मके एतस्मिन् सम्मेलने पर्यावरणविशेषज्ञाः, नीतिनिर्मातारः अथ कार्यकर्तारः महत्त्वपूर्णेषु पर्यावरणीयप्रकरणेषु चर्चां करिष्यन्ति। बिहार राज्ये ऐषमः विधानसभा निर्वाचनम् आलक्ष्य राजनीतिकदलानि सज्जतां समाचरन्ति। एतस्मिन् क्रमे भारतीय जनता पार्टी दलस्य वरिष्ठः नेता अथ केन्द्रीय गृहमन्त्री अमित शाहः अद्य बिहार राज्यं गच्छति। असौ तत्र पटनानगरे भाजपादलस्य नेतृभिः समं समुपवेशनं कुर्यात् अथ आगामिनं निर्वाचनम् उद्दिश्य रणनीतिविषये चर्चां कुर्यात्। एतदतिरिच्य अमित शाहः भाजपा इति दलस्य कार्यकार्योपवेशने अपि सहभागितां समाचरेत्। प्रधानमन्त्री नरेन्द्र मोदी नवदेहलीस्थे भारत मण्डपम् इत्यत्र TV9 नेटवर्क समिट इत्येतत् सम्मेलनं सम्बोधितवान्। व्हाट इंडिया थिंक्स टुडे इत्ययं द्विदिवसीय कार्यक्रमः अस्ति, यत्र राजनीति, खेल, चलच्चित्रालय, उद्योगजगतः गणमान्याः प्रतिष्ठिताः उपस्थिताः अभवन्। प्रधानमन्त्री स्वसम्बोधने वैश्विकमञ्चे भारतस्य विवर्धमानप्रभावं चर्चितवान्। भारतस्य आर्थिकविकासस्य भव्यगतिं कथयन् प्रधानमन्त्री उक्तवान् यत् देशे एकस्मिन् दशके 25 कोटितोऽधिकजनाः निर्धनरेखातः बहिरागताः। प्रधानमन्त्री उक्तवान् यत् विदेशनीतौ भारतं प्रथमदेशः इत्येवं मन्त्रः सिद्धः। एक जमाने में भारत की पॉलिसी थी सबसे समान रूप से दूरी बनाकर चलो, इक्वी डिस्टेंस की पॉलिसी। आज के भारत की पॉलिसी है सबके समान रूप से करीब होकर चलो, इक्वी क्लोजनेस की पॉलिसी। दुनिया के देश भारत की ओपिनियन को, भारत के इनोवेशन को, भारत के एफर्ट्स को जैसा महत्व आज दे रहे हैं वैसा पहले कभी नहीं हुआ।
प्रधानमंत्री नरेंद्र मोदी अन्ताराष्ट्रिय सौर संघटन सदृशीनां भारतस्य वैश्विक योजनानां गणनां कारितवान्। प्रधानमंत्री उक्तवान् यत् भारतेन मोनोपोली इत्येतत् न अपितु मानवता सर्वोपरि स्थापिता अस्ति। एतेन वैश्विक नीति निर्धारणे भारतस्य वर्धमान प्रतिभागितायाः अपि चर्चा कृता। प्रधानमंत्री धनागार क्षेत्रे संजात विकासस्य तज्जात लाभस्य च चर्चा कृता। प्रधानमंत्री उक्तवान् यत् धनागाराणां एनपीए इत्येतत् क्षीणं लाभश्च उच्चतरं प्राप्तम्। नैतावदेव यैः लुण्ठितं तैश्च प्रत्यावर्तनीयमपि भवति। जिन लोगों ने जनता को लूटा है उनको भी अब लूटा हुआ धन लौटाना पड़ रहा है। जिस ईडी को दिन रात गालियां दी जा रही है, ईडी ने 22,000 करोड़ रुपए से अधिक वसूले हैं। ये पैसा कानूनी तरीके से उन पीड़ितों तक वापस पहुंचाया जा रहा है जिनसे ये पैसा लूटा गया था। प्रधानमन्त्रिणः नरेन्द्रमोदिनः अध्यक्षतायां गतदिने केन्द्रीयपरिषदः उपवेशने अनेके महत्त्वाधायि निर्णयाः गृहीतं गताः। एतदनु प्रायः भूयोऽपि 22,000 कोटि राशेः पीएलआई योजनायै स्वीकृतिः दत्ता। केन्द्रीयपरिषदा वैद्युतापूर्तिशृङ्खलायां भारतम् आत्मनिर्भरं कर्तुं वैद्युतघटकविनिर्माणयोजनायै स्वीकृतिः दत्ता। तत्रैव परिषदा कोटिशः कृषकेभ्यः प्रायः 7.15 लक्षकोटिराशेः एनबीए सब्सिडी इत्येतदर्थं स्वीकृतिः प्रदत्ता। केन्द्रीयपरिषदः निर्णयान् सूचयन् केन्द्रीयमन्त्री अश्विनी वैष्णवः उक्तवान् यत् कोसी नदी जलं मेची नद्या योजनाय 200 कोटिराशेः परियोजनायै स्वीकृतिः प्रदत्ता। अनया परियोजनया महान् आर्थिकः लाभः भविष्यति अथ आपदा प्रबन्धने अपि महत्त्वपूर्णसहायता प्राप्ता भविष्यति। सहैव बिहारराज्ये चतुर्मार्गपरां वीथिकां कर्तुं स्वीकृतिः दत्ता। केन्द्रीयपरिषदा केन्द्रीयप्रशासनिककर्मचारिभ्यः पेन्शन् इत्येतत् धारकेभ्यश्च महंगाई भत्ते अर्थात् महार्हता राशेः एकम् अतिरिक्तम् अंशं प्रवर्तनाय स्वीकृतिः दत्ता। अपरश्च महार्हता राशिः 35% संवर्ध्य 5% कृतम्। प्रधानमन्त्रिणः नरेन्द्रमोदिनः थाईलैंड यात्रायाः सूचनां सचिवः जयदीप मजूमदारः प्रदत्तवान्। एतत् सन्दर्भे सः उक्तवान् यत् प्रधानमन्त्री नरेन्द्रमोदी 6ठे बिम्स्टेक इत्यभिधेये शिखरसम्मेलने भागग्रहणाय थाईलैंड देशं गच्छेत्। एतत्काले प्रधानमन्त्री एप्रिल मासस्य तृतीय-चतुर्थ दिनाङ्कं थाईलैंड देशीयायाम् आधिकारिकयात्रायां स्यात्। प्रधानमन्त्री मोदिनः श्रीलंका यात्रा विषये विदेशसचिवः विक्रम मिस्त्रीः उक्तवान् यत् बैंकॉक इत्यत्र बिम्स्टेक शिखरसम्मेलनस्य पश्चात् प्रधानमन्त्री नरेन्द्र मोदी एप्रिल मासस्य चतुर्थ दिनाङ्कतः 6 दिनाङ्कं यावत् श्रीलंका यात्रायां स्यात्। प्रधानमन्त्री मोदी श्रीलंका देशस्य राष्ट्रपतेः अनुराग कुमार दिसानायके इत्येतस्य निमन्त्रणे श्रीलंका यात्रायां स्यात्। तत्रैव म्यांमार देशे पुनः अनुभूतं गतः भूकम्पः। भारतेन सहायतायै तावत् उत्थापितं पदक्रमम् एतदनु हिण्डन् एयरबेस् इत्यतः प्रायः 15 टन् परिमित साहाय्यशाकल्यं म्यांमार देशं प्रति प्रेषितं गतम्। तावत् ह्यः थाईलैंड म्यांमार इत्यनयोः अनेकभागेषु महान् भूकम्पः अनुभूतः आसीत्। म्यांमार देशे 7.7 रिक्टर इति परिमिते तीव्रभूकम्पस्य पश्चात् 6 क्षेत्रेषु राज्येषु च आपत्कालस्थितिः घोषितं गता। तत्र एतस्मिन् समये अनेकभागेषु अशान्तिः अस्ति। एतस्मादेव अत्र प्रापणं सुगमं नास्ति। सहैव विविधक्षेत्रेषु सेना केन विधिना साहाय्यकार्यं कुर्यादिति स्थितिरपि नास्ति स्पष्टम्। अथापि थाईलैंड देशस्य बैंकॉक इति राजधान्यामपि भूकम्पः अनुभूतः।
थाईलैंड देशस्य रक्षामन्त्री अकथयत् यत् भूकम्पेन उच्चनिर्माणाधीनभवनतैः तत्र 90 जनाः लुप्ताः, 3 दिवङ्गताः। राजधान्यां भारतीयदूतावासे चियांग माई इत्यत्र वाणिज्यदूतावासस्य सर्वे सदस्याः रक्षिताः। आपत्स्थितौ थाईलैंड देशे भारतीयनागरिकाः आपत्कालीने साहाय्याङ्के सम्पर्काय परामृश्यन्ते। अतोपि भारतस्य पूर्वोत्तरवर्ति राज्यस्य मेघालयस्य अनेकभागेषु अपि भूकम्पः अनुभूतं गतः। प्रधानमन्त्री नरेन्द्र मोदी म्यांमार थाईलैंड इत्यनयोः देशयोः सञ्जात भूकम्पे चिन्तां व्यक्तीकृतवान्। सः सामाजिक सञ्चारपटले एक्स इत्यत्र लिखितवान् यत् म्यांमार थाईलैंड इत्यनयोः भूकम्पपरया स्थित्या चिन्तितः अस्मि। सर्वेषां सुरक्षायै प्रमुदितायै च प्रार्थये। भारतं सर्वसम्भवसहायतायै सन्नद्धमस्ति। एतत् सम्बन्धे अस्माभिः स्वाधिकारिणः सन्नद्धान् स्थातुम् उक्ताः। सहैव विदेशमन्त्रालयः म्यांमार थाईलैंड इत्यनयोः प्रशासनेन सार्धं सम्पर्के स्थातुम् उक्तः। गुरुग्राम स्थिते विश्वशान्तिकेन्द्रे आध्यात्मिक व्याख्यानम् अथ डायबिटीस् इति रोगं च अवलम्ब्य निःशुल्कं कार्यशालायाः आयोजनम् अभवत्। एतस्मिन् कार्यक्रमे मुख्यः वक्ता प्रधानमन्त्रिणः नरेन्द्र मोदी इत्येतस्य योगपरामर्शदः पद्मश्रीः डॉक्टर HR नागेन्द्रः उपस्थितः अभवत्। अत्रान्तरे विश्वशान्तिकेन्द्रस्य अथ अहिंसा विश्वभारती इत्येतस्य संस्थानस्य संस्थापकः आचार्यः लोकेशवर्यः उक्तवान् यत् योगध्यानद्वारा मानसिक वैश्विकेति उभयविधा अपि शान्तिः सम्भवा। भारतस्य प्राचीनज्ञानं योगं समस्तमपि विश्वम् अनुकरोति। असौ एतदपि उक्तवान् यत् विश्वशान्तिकेन्द्रं स्वस्थसमृद्धभारतस्य निर्माणाय निरन्तरं प्रयत्नं करिष्यति। तत्रैव कार्यक्रमे उपस्थितः प्रधानमन्त्रिणः मोदी इत्येतस्य योगगुरुः अथ स्वामी विवेकानन्द योगानुसन्धानसंस्थानस्य संस्थापककुलपतिः पद्मश्री डॉक्टर HR नागेन्द्रः योगस्य विभिन्नानाम् आयामानां विस्तृतसूचनां प्रकाशितवान्। अथ कार्यशालायाम् उपस्थितान् जनान् प्राणायामयोगाभ्यासार्थं परामृष्टवान्। एतद्धि वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।